विक्रमेश्वर महादेव नमः विक्रमेश्वर महादेव नमः विक्रमेश्वर महादेव नमः श्रीमद् भगवत महापुरुष श्री विष्णु राज्ञ प्रवृत्त मानस श्री ब्रह्मो द्वितीय परार्धे श्री तमे कलियुगे कलिप्रदं चरणे भूवर्लोके भारतखंडे अस्मिन् नमः विक्रमेश्वर देवता समक्ष श्रावण मास निमित्तः

निजं निर्गुणं निर्विकल्पम् निरीहं चिदाकाशमाकाशवासं माकाशवासम् निराकारम् गिराज्ञानौदीतमीशं गिरीशम् करालम् करालं कालम् कृपालं गुणाकार संसार ाद्रिशङ्कासगौरी गम्भीरम् मनोभूतकौटी प्रवासी शरीरम् सुर